మీ పేరు గోత్రం మనసులో అనుకోండి సార్. గోత్రస్య నామధేయస్య పత్ని సమేతస్య పుత్రస్య సపుత్రకస్య సబాంధకస్య క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివర్ధిర్థం సకల కార్య అనుకూల సిద్ధార్థం శ్రీ పద్మావతి సమేత శ్రీ వెంకటేశ్వర స్వామినః కళ్యాణోత్సవ ఆచార్యముఖేన అద్య కరిష్యే. గోవింద లక్ష్మీ రమణ గోవింద. कौशेयपीतवसनामरविन्दनेत्रां पद्मद्वयाभयवरोद्यत पद्महस्ताम् उद्यर्चतार्कसदृशीं परमाङ्कसंस्थां ध्यायेद्विधीशनुतपादयुगां ಜನಿತ್ರೀಂ. ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ನೇರ ಪ್ರಸಾರವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಪುಣ್ಯಪ್ರದವಾದ ಈ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆದರದ ಸ್ವಾಗತ, ಸುಸ್ವಾಗತ. ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಬಂದ ಭಕ್ತರಿಂದ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿದ್ದಾರೆ ಅರ್ಚಕವರೇಣ್ಯರು. ಲೋಕಕ್ಷೇಮಾರ್ಥವಾಗಿ ನಡೆಸ್ತಾ ಇರತಕ್ಕಂತಹ ಈ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮದಿಂದ ಆರಂಭವಾಗುವಂತಹದ್ದು. ಅದರಲ್ಲಿಯೂ ಕೂಡ ನಿರ್ವಿಘ್ನವಾಗಿ ಪರಿಸಮಾಪ್ತಿಯನ್ನು ಪಡೆಯಬೇಕು ಅನ್ನುವ ಆಲೋಚನೆಯಿಂದ ಗಣಪತಿಯ ಪೂಜೆಯ ಸ್ಥಾನದಲ್ಲಿ ವಿಶ್ವಕ್ಸೇನನ ಪೂಜೆಯನ್ನು ವೈಖಾನಸ ಆಗಮ ಹಾಗೂ ಪಾಂಚರಾತ್ರ ಆಗಮ ಶ್ರೀ ವೈಷ್ಣವ ಆಗಮಗಳಿಗೆ ಸಂಬಂಧಪಟ್ಟಂತೆ ಮಾಡುತ್ತಾರೆ. ಅದೇ ನಿಟ್ಟಿನಲ್ಲಿ ಈಗ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಸಕಲ ವಿಘ್ನಗಳನ್ನು ದೂರ ಮಾಡು ಎಂಬುದಾಗಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸಿ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿದ್ದಾರೆ. ಇಂತಹ ಶ್ರೇಷ್ಠವಾಗಿರ್ತಕ್ಕಂತಹ ತಾಯಿಯ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವ ಭಾಗ್ಯವನ್ನು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯವರು ನಮ್ಮೆಲ್ಲರಿಗೆ ಕಲ್ಪಿಸಿಕೊಟ್ಟಿದ್ದಾರೆ. ನಾವೆಲ್ಲರೂ ಅದರ ಸದುಪಯೋಗವನ್ನು ಪಡೆದುಕೊಂಡು ಧನ್ಯರಾಗೋಣ. ಬಂಧುಗಳನ್ನು, ಬಾಂಧವರನ್ನು, ಮಿತ್ರರನ್ನು ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳನ್ನಾಗಿ ಮಾಡಿ ನಮ್ಮ ಕರ್ತವ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ನಿಭಾಯಿಸೋಣ. ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರಿಗೆ ಅತ್ಯಂತ ಪ್ರಿಯನಾಗಿರ್ತಕ್ಕಂಥವನು ಭಗವಂತ. ಭಗವಂತನಿಗೆ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ಬಹಳ ಪ್ರಿಯರಾಗಿರ್ತಕ್ಕಂಥವರು. ಹೀಗೆ ಪರಸ್ಪರ ಪ್ರೇಮ ಅನುರಾಗದಲ್ಲಿ ಇವರಿಬ್ಬರನ್ನು ಮೀರಿಸಿದಂತಹ ವ್ಯಕ್ತಿ ಮತ್ತೊಬ್ಬರು ಇಲ್ಲವೇ ಇಲ್ಲ. ಪರಸ್ಪರ ಅನುರಾಗವನ್ನು ತೋರುತ್ತಾ ಲೋಕ ಕಲ್ಯಾಣ ಕಾರ್ಯದಲ್ಲಿ ನಾನು ಮುಂದೆ ನಾನು ಮುಂದೆ ಎಂಬುದಾಗಿ ಸರ್ವದಾ ಲೋಕ ಕಲ್ಯಾಣ ಕಾರ್ಯದಲ್ಲಿ ನಿರತರಾಗಿರುತ್ತಾರೆ. ಇಂತಹ ತಾಯಿಯ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆಯ ನಂತರ ನಾವೆಲ್ಲರೂ ಕೂಡ ಆ ಭಗವಂತನಿಗೆ ಬಲಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ಟುವುದನ್ನು ನೋಡ್ತೇವೆ. ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಕಂಕಣ ಧಾರಣೆಯನ್ನು ನೋಡ್ತೇವೆ. ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತದ ಸಮರ್ಪಣೆಯನ್ನು ಮಾಡುವುದನ್ನು ಕೂಡ ನಾವು ನೋಡುತ್ತೇವೆ. ಅದಾದ ನಂತರ ಕನ್ಯಾದಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯ, ತಾಯಿಗೂ ಹಾಗೂ ಭಗವಂತನಿಗೂ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ಹರಿವಾಣ, ಅದರ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿಯನ್ನು ಇರಿಸಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ಆ ಮಂತ್ರಾಕ್ಷತೆಯನ್ನು ಸ್ವಾಮಿಗೂ ತಾಯಿಗೂ ಅರ್ಪಿಸಿ ಪುಷ್ಪಮಾಲೆಯನ್ನು ತಾಯಿಯ ಸಿಂಹಾಸನಕ್ಕೆ ಅರ್ಪಿಸುತ್ತಾರೆ. ತದನಂತರ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯನ್ನು ಮಾಡಿ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಮಾಂಗಲ್ಯ ಧಾರಣೆ, ಮಾಲಾ ಪರಿವರ್ತನೆ, ಅಕ್ಷತಾರೋಪಣ, ಹೀಗೆ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಪಾಂಚರಾತ್ರ ಆಗಮ ಹೇಳಿದ ವಿಧಿವಿಧಾನಗಳನ್ನು ಅನುಸರಿಸುತ್ತಾ ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಆಚರಿಸಲ್ಪಡುತ್ತದೆ. ಶುಕಕ್ಷೇತ್ರ ಅಂತಲೂ ಕೂಡ ಇದನ್ನು ಹೇಳ್ತಾರೆ. ಕಲ್ಯಾಣಪುರ ಎಂಬುದಾಗಿಯೂ ಕೂಡ ಈ ಕ್ಷೇತ್ರಕ್ಕೆ ಹೆಸರಿದೆ. ಇಂತಹ ಕ್ಷೇತ್ರದಲ್ಲಿ ಸಕಲ ವೇದಗಳ ಆಗಮಗಳ ಅಭಿಮಾನಿನಿಯಾದಂತಹ ತಾಯಿ ತನ್ನ ಈ ಉತ್ಸವದಲ್ಲಿ ವಿಶೇಷವಾದ ಸೇವೆಯನ್ನು, ವೇದ ಪಾರಾಯಣ ರೂಪವಾದಂತಹ ಸೇವೆಯನ್ನು ಪಡೆದುಕೊಳ್ಳುತ್ತಾಳೆ. ಆ ವೇದ ಪಾರಾಯಣವನ್ನು ಕೇಳುವ ಭಾಗ್ಯ ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಡೆದುಕೊಂಡಂಥವರಾಗಿದ್ದೇವೆ. ಆದ್ದರಿಂದ ಸಂಪೂರ್ಣ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಸಂದರ್ಭದಲ್ಲಿ ವೇದ ಪಂಡಿತರು ಋಗ್ವೇದ, ಯಜುರ್ವೇದ, ಸಾಮವೇದ, ಅಥರ್ವ ವೇದಗಳ ಪಂಡಿತರು ಆಯಾಯ ವೇದಗಳನ್ನು ಪಠಿಸುತ್ತಾರೆ. ಆ ವೇದ ಪಾರಾಯಣನ ಪ್ರಿಯರನ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ, ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ, ಇದರಲ್ಲಿ ವೇದ ಮಂತ್ರಗಳನ್ನು ನಾವು ಕೇಳುತ್ತಾ ಈ ವಿಶಿಷ್ಟವಾದಂತಹ ಉತ್ಸವವನ್ನು ವೀಕ್ಷಿಸಿ ಧನ್ಯರಾಗೋಣ. ತಾಯಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೃಪೆಗೆ, ಶ್ರೀನಿವಾಸ ದೇವರ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗೋಣ. ನಮಃ ಪದ್ಮಾವತ್ಯೈ ಪದ್ಮಾವತಿ ಹೃದಯವಲ್ಲಭ ಗೋವಿಂದ ಗೋವಿಂದ ಪದ್ಮಾವತಿ ರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ ಎಂಬುದಾಗಿ ಗೋವಿಂದನ ನಾಮಸ್ಮರಣೆಯನ್ನು ತಾಯಿಯೊಂದಿಗೆ ಸೇರಿ ಮಾಡಿದ್ದು ಅಂತಂದಾಗ ತಾಯಿಗೆ ಬಹಳ ಆನಂದ ಅನ್ನುವಂತಹದ್ದು ಉಂಟಾಗ್ತದೆ. ಕ್ಲೇಶೋಧಿಕತರಸ್ತೇಷಾಂ ಅವ್ಯಕ್ತಾಸಕ್ತಚೇತಸಾಂ ನಮಃ ಪದ್ಮಾವತಿ. ದೇವ ಜನಾಃ ಪುನಂತು ಮನವೋಧಿಯ ಪುನಂತು ವಿಶ್ವ ಆಯವಃ. ॐ अग्रे अपश्यत् घृतपदीति घृतपदी इति आहायत् एव अस्यै पदात् घृतम् अपीड्यत यत् एव अस्यै पदात् घृतम् अपीड्यत तस्मात् एवम् आह मैत्रावरुणीति मैत्रावरुणी इति आह मित्रावरुणाविति मित्रावरुणौ हि एनाम् समैरयतामिति सम् ऐरयतां ब्रह्म देवकृतमिति देवाकृतम् उपहूतमित्युपाहूतम् इति आह ब्रह्म एव उपेति ह्वयते दैव्या आह अध्वर्यवः उपहूता इत्युपाहूताः उपहूता इत्युपाहूताः मनुष्या आह इति आह देवमनुष्यानिति देवमनुष्यान् एव उपेति ह्वयते ये इमं यज्ञम् अवान् ये यज्ञपतिमिति यज्ञापतिं वर्धान् इति आह यज्ञाय च एव यजमानाय च आशिषमित्या आशिषम् एति शास्ते। उपहूते इत्युपहूते द्यावा पृथिवी इति द्यावा पृथिवी इति आह द्यावा पृथिवी इति द्यावा पृथिवी एव उपेति ह्वयते पूर्वजे इति पूर्वजे ऋतावरी इत्यर्तावरी इति आह पूर्वजे इति पूर्वजे हि एते इति ऋतावरी इत्यर्तावरी देवी इति देवपुत्रे इति देवपुत्रे इति आह देवी इति हि देवपुत्रे एते इति देवपुत्रे इति देवपुत्रे उपहूत इत्युपहूतः अयं यजमानः इति आह यजमानम् एव उपेति ह्वयते। उत्तरस्यामित्युत्तरस्यां देवयज्ञायामिति देवयज्ञायाम् उपहूत इत्युपहूतः भूयसि हविष्करण इति हविः करणे उपहूत इत्युपहूतः दिव्ये धामन् उपहूत इत्युपहूतः इति आह प्रजेति प्राजा वै उत्तरेत्युत्तरा देवयज्ञेति देवयज्ञा पशवः भूयः हविष्करणमिति हविः करणं सुवर्ग इति सुवहागः लोकः दिव्यं धाम इदम् असि इति एव यज्ञस्य प्रियं धाम उपेति ह्वयते विश्वम् अस्य प्रियम् उपहूतमित्युपहूतम् इति आह अछम्बट्कारमित्यछम्बट्कारम् एव उपेति ह्वयते। पशवः वै इडा स्वयम् एति दत्ते कामम् एव आत्मना पशूनाम् एति दत्ते न हि अन्यः कामम् पशूनां प्रयच्छतीति प्रयच्छति वाचः पतये त्वा आहुतं प्रेति अश्नामि इति आह वाचम् एव भागधेयेनेति भागधेयेन प्रीणाति सदसः पतये त्वा हुतं प्रेति अश्नामि इति आह स्वगाकृत्या इति स्वगाकृत्यै चतुरवत्तमिति चतुः अवत्तं भवति हविः वै चतुरवत्तमिति चतुः अवत्तं पशवः चतुरवत्तमिति चतुः अवत्तं यत् होता प्राश्नीयादिति प्राश्नीयात् होता आर्तिम् एति ऋच्छेत् यत् अग्नौ जुहुयात् रुद्राय पशून् अपीति दध्यात् अपशुः यजमानः स्यात् वाचः पतये त्वा आहुतं प्रेति अश्नामि इति आह परोक्षमिति परः अक्षम् एव एनत् जुहोति सदसः पतये त्वा हुतं प्रेति अश्नामि इति आह स्वगाकृत्या इति स्वगाकृत्यै प्रेति अश्न्यन्ति तीर्थे एव प्रेति अश्न्यन्ति दक्षिणां ददाति तीर्थे एव दक्षिणां ददाति पीति वै एतत् यज्ञं छिन्दन्ति यत् मध्यतः प्राश्न्यन्तीति प्राश्न्यन्ति अद्भिरित्यद्भिः मार्जयन्ते आपः वै सर्वाः देवताः देवताभिः एव यज्ञं समिति तन्वन्ति देवाः वै यज्ञात् रुद्रम् अन्तः आयन् सः यज्ञम् अविध्यत् तं देवाः अभिसमिति अगच्छन्त कल्पतां नः इदम् इति ते अब्रुवन् स्विष्टमिति सु इष्टं वै नः इदं भविष्यति यत् इमं राधयिष्यामः इति तत् स्विष्टकृत इति स्विष्टकृतः स्विष्टकृत्वमिति स्विष्टकृतत्वं तस्य आविद्धमित्या विद्धं निरुति अकृन्तन् यवेन सम्मितमिति सम्मितं तस्मात् यवमात्रमिति यवमात्रम् अवेति द्येत् यत् ज्यायः अवद्येदित्यवाद्येत् रोपयेत् तत् यज्ञस्य यत् उपेति च स्तृणीयात् अभीति च घारयेत् उभयतः सग्विश्वायीत्युभयतः सग्विश्वायी कुर्यात् अवदायेत्यवादाय अभीति घारयति द्विः समिति पद्यते विपादिति द्विपात् यजमानः प्रतिष्ठित्या इति प्रतिस्थित्यै यत् तिरश्चीनम् अतिहरेदित्यति हरेत् अनभिविद्धमित्यनभिविद्धं यज्ञस्य अभीति विध्येत्। अग्रेण परीति हरति तीर्थेन एव परीति हरति तत् पूष्णे परीति अहरन् तत् पूषा प्राश्येति प्राश्यादतः अरुणत् तस्मात् पूषा प्रपिष्टभाग इति प्रपिष्टा भागः अदन्तकः हि तं देवाः अब्रुवन् वीति वै अयम् आर्धि अप्राशित्रिय इत्यप्राशित्रियः वै अयम् अभूत् इति तत् बृहस्पतये परीति अहरन् सः अबिभेत्। बृहस्पतिः इत्थं वावास्यः आर्तिम् एति अरिष्यति इति सः एतं मन्त्रम् अपश्यत् सूर्यस्य त्वा चक्षुषा प्रतीति पश्यामि इति अब्रवीत् न हि सूर्यस्य चक्षुः किं चन हिनस्ति सः अबिभेत् प्रतिगृह्णन्तमिति प्रतिगृह्णन्तं वा आहिगंसिष्यति इति देवस्य त्वा सवितुः प्रसव इति प्रासवे अश्विनोः बाहुभ्यामिति बाहुभ्यां पूष्णः हस्ताभ्यां प्रतीति गृह्णामि इति अब्रवीत् सवितृप्रसूत इति सवितृप्रसूतः एव एनत् ब्रह्मणा देवताभिः प्रतीति अगृह्णात् सः अबिभेत् प्राश्न्यन्तमिति प्राश्न्यन्तं मा आहिगंसिष्यति इति अग्नेः त्वा आस्येन प्रेति अश्यामि इति अब्रवीत् न हि अग्नेः आस्यं किं च न हिनस्ति सः अबिभेत्। प्राशितमिति प्राशितं वा आहिगंसिष्यति इति ब्राह्मणस्य उदरेण इति अब्रवीत् न हि ब्राह्मणस्य उदरं किं च न हिनस्ति बृहस्पतेः ब्रह्मणा इति सः हि ब्रह्मिष्ठः अपेति वै एतस्मात् प्राणा इति प्राणाः क्रामन्ति यः प्राशित्रमिति प्राशित्रं प्राश्नातीति प्राश्नाति अद्भिरित्यद्भिः मार्जयित्वा प्राणानिति प्राणान् समिति मृशते अमृतं वै प्राणा इति प्राणाः अमृतम् आपः प्राणानिति प्राणान् एव यथास्थानमिति यथास्थानम् उपेति ह्वयते। अग्निध इत्यग्नि इधे एति दधाति अग्निमुखानित्यग्निमुखान् एव ऋतून् प्रीणाति समिधमिति सम् इधम् एति दधाति उत्तरासामित्युत्तरासाम् आहुतीनामित्याहुतीनाम् प्रतिष्ठित्या इति प्रतिस्थित्यै अथो इति समिद्वतीति समितवती एव जुहोति परिधीनिति परिधीन् समिति मार्ष्टि पुनाति एव एनान् सकृत् सकृदिति सकृत् सकृत् समिति मार्ष्टि पराङ् इव हि एतरिः यज्ञः चतुः समिति पद्यते चतुष्पाद इति चतुः पादः। पशवः पशून् एव अवेति रुन्धे ब्रह्मन् प्रेति स्थास्यामः इति आह अत्र वै एतरिः यज्ञः श्रितः यत्र ब्रह्मा यत्र एव यज्ञः श्रितः ततः एव एनम् एति रभते यत् हस्तेन प्रमीवेदिति प्रमीवेत् वेपनः स्यात् यत् शीर्ष्णा शीर्षक्तिमानिति शीर्षक्तिमान् स्यात् यत् तूष्णीम् आसीत असम्प्रत्त इत्यसम्प्रत्तः यज्ञः स्यात् प्रेति तिष्ठा इति एव ब्रूयात्। वाची वै यज्ञः श्रितः यत्र एव यज्ञः श्रितः ततः एव एनं सम्प्रेति यच्छति देव सवितः एतत् ते प्रेति आह इति आह प्रसूत्या इति प्रसूत्यै बृहस्पतिः ब्रह्मा इति आह सः हि ब्रह्मिष्ठः सः यज्ञं पाहि सः यज्ञपतिमिति यज्ञपतिं पाहि सः मां पाहि इति आह यज्ञाय यजमानाय आत्मने तेभ्यः एव आशिषमित्य आशिषम् एति शास्ते अनार्त्यै आश्राव्येत्य आश्राव्य आह देवान् यज इति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति इष्टाः। देवताः अथ कतमे एते देवाः इति छन्दागंसि इति ब्रूयात्। गायत्रीं त्रिष्टुभं जगतीम् इति अथो इति खलु आहुः। ब्राह्मणाः वै छन्दागंसि तान् एव तत् यजति। देवानां वै इष्टाः देवताः आसन्। अथ अग्निः न उदिति अज्वलत् तं देवाः आहुतिभिरित्याहुतिभिः अनुयाजेष्वित्यनुयाजेषु अन्विति अविन्दन् यत् अनुयाजानित्यनुयाजान् यजति यज्ञम् एव तत् समिति इन्धे। एतदुः वै नाम आसुरः आसीत्। सः एतरिः यज्ञस्य आशिषमित्य आशिषम् अवृङ्क्त यत् ब्रूयात् एतत्। द्यावा पृथिवी इति द्यावा पृथिवी भद्रम् अभूत्। एतदुम् एव आसुरं यज्ञस्य आशिषमित्य आशिषं गमयेत्। इदं द्यावा पृथिवी इति द्यावा पृथिवी भद्रम् अभूत् इति एव ब्रूयात्। यजमानम् एव यज्ञस्य आशिषमित्य आशिषं गमयति। आर्ध्म सूक्तवाकमिति सूक्तवाकम् उत नमो वाकमिति नमः वाकम्। इति आह इदम् अरात्मा इति वाव एतत् आह उपश्रित इत्युपश्रितः दिवः पृथिव्योः इति आह द्यावा पृथिव्योरिति द्यावा पृथिव्योः हि यज्ञः उपश्रित इत्युपश्रितः ओमन्वति इत्योमन्वति एते अस्मिन् यज्ञे यजमान द्यावा पृथिवी इति द्यावा पृथिवी। द्यावा पृथिवी इति द्यावा पृथिवी भद्रम् अभूत् इति एतदुम् एव असुरं यज्ञस्य आशिषमित्य आशिषं गमयेत्। इदं द्यावा पृथिवी इति द्यावा पृथिवी भद्रम् अभूत् इति एव ब्रूयात्। यजमानस्य एव यज्ञस्य आशिषमित्य आशिषं गमयति। यजमानम् एव यज्ञस्य आशिषमित्य आशिषं गमयति। आत्मा सूक्तवाकमिति सूक्तवाकम् उत नमो वाकमिति नमः वाकम् इति आह। इदम् अरात्मा इति वाव एतत् आह। उपश्रित इत्युपश्रितः दिवः पृथिव्योः इति आह। द्यावा पृथिव्योरिति द्यावा पृथिव्योः हि यज्ञः उपश्रित इत्युपश्रितः ओमन्वति इत्योमन्वति एते अस्मिन् यज्ञे यजमान द्यावा पृथिवी इति द्यावा पृथिवी स्ताम् इति आह। आशिषमित्य आशिषम् एव एताम् एति शास्ते यत् सुपावसानेति सु उपावसाना च सध्यवसानेति सु अध्यवसाना च इति प्रमायुक इति प्रामायुकः यजमानः स्यात्। यदा हि प्रमीयत इति प्रमीयते अथ इमाम् उपावस्यतीत्युप अवस्यति सोपचरणेति सोपचरणेति सु उपचरणा च स्वधिचरणेति सु अधिचरणा च इति एव ब्रूयात्। वरीयसीम् एव अस्मै गव्यूतिम् एति शास्ते न प्रमायुक इति प्रामायुकः भवति। तयोः आविदीत्य आविदि अग्निः इदं हविः अजुषत इति आह। याः अयाक्ष्मा देवता आह ताः अरीरधाम इति वाव एतत् आह। यत् न निर्दिशेदिति निः दिशेत्। प्रतिवेशमिति प्रतिवेशं यज्ञस्य आशीरित्य आशीः गच्छेत् एति शास्ते अयं यजमानः असौ इति आह। निर्दिश्येति निः दिश्य एव एनं सुवर्गमिति सुवहागं लोकं गमयति। आयुः एति शास्ते सुप्रजास्त्वमिति सुप्रजाः त्वम् एति शास्ते इति आह। आशिषमित्य आशिषम् एव एताम् एति शास्ते सजातवनस्यामिति सजातवनस्याम् एति शास्ते इति आह। प्राणा इति प्राणाः वै सजाता इति सा जाताः प्राणानिति प्राणान् एव न अन्तः एति तत् अग्निः देवः देवेभ्यः वनते वयम् अग्नेः मानुषाः इति आह अग्निः देवेभ्यः वनुते वयं मनुष्येभ्यः इति वाव एतत् आह। इह गतिः वामस्य इदं च नमः देवेभ्यः इति आह याः च एव देवताः यजति याः च न ताभ्यः एव उभयीभ्यः नमः करोति आत्मनः अनार्त्यै देवाः वै यज्ञस्य स्वगाकर्तारमिति स्वगाकर्तारं न अविन्दन् ते। देवीर्भिष्टाय आपो भवन्तु पीतये संजोर्भिश्रावन्तु नः। ॐ धीति भाजे अनाजन् वाचो अग्रह्मनासा भाजे वादन्धृतानि तृतीयेन ब्रह्माणा वावृधानास्तरीयेणामन्वतनामाधेनोः सवेद पुत्रः पितरं समातरं ससोनिर्भूवत्स भूवत् पुनर्मखः सद्यामोर्णोदन्तरिक्षं स्वाहा स इदं विश्वा मभवत्स आभावत् अधर्वाणं पितरं देवबन्धुं मातर्गर्भं पितरसंजुवानं य इमं यज्ञं मनसा चकेत प्रणो वोचस्तमिहेह ब्रावः। अयाविष्ठा जनयन् कर्वाराणि तहि घृणीरुर्वराय गातुः। स प्रत्युदैद्धरणं मध्वो अग्रं स्वया तन्वा मैरयत एकायाच दशभिश्चाजुहुते द्वाभ्यामिष्टजे विंशत्या च तिसृभिश्च वहासे त्रिंशता च वियुग्भिर्वाय इहता विमुञ्च यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानस्तजन्त यत्र पूर्वे साध्याः सन्ति देवाः। यज्ञो बाभूवस आबाभूवस प्रजज्ञे सवो वावृधे पुनः स देवानामधिपतिर्बभूवसो अस्मासु द्रवीणमादधातु। यद्देवा देवान् हविराजाजन्तामर्त्यान् मनसामर्त्येन मदे एम तत्रा परमे व्यो मन्पस्येम तददीतो सूर्यस्य यत्पुरुषेण हविषा यज्ञं देवा अतन्वत अस्ति न तस्मादोजे यो यद्विहव्येने मुग्धा देवा उतसनाया जन्तोतगोरङ्गैः पुरुधाया जन्त य इमं यज्ञं मनसा चकेत प्रणो वोचस्तमिहेह ब्रावः। अदितिर्जोरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं मही मूषु मातरं सुव्रतानामृतस्य पत्नीमवासे हवामहे तु विक्षत्रामजरन्तीं मुरोचिं सुचर्माणमदितिं सुप्रणीतिं दैवीं नावं स्वरित्रामणागसो अश्रावन्तीमारुहेमा स्वस्तये वाजस्य नुप्रासवे मातरं महीमदितिर्नाम वचासा करामहे। यस्या उपस्था उर्वा अन्तरिक्षं सा नः शर्म त्रिवरो धन्यच्छात् तते पुत्राणामदितेर्कारिषमवा देवानां बृहतामानर्मणां तेषां हि धामागभिषक्सा मुद्रियं नैनान्नमासा परो अस्ति कश्चन। भद्रादधिश्रेय प्रेहि बृहस्पतिः पुर एता ते अस्तु। अथेममस्यावर आपृथिव्या आरे शत्रुं कृणुहि सर्वा वीरम्। प्रपाथे पथामाजनिष्टपूटा प्रपाथे दिवः प्रपाथे पृथिव्याः। उभे अभिप्रियता मे सदस्थे आच परा आच चरति प्रजानन्। पूषे मा आशा अनुवेद सर्वाः स अस्माौ अभायतमेन नेषत्। स्वस्तिदा आघ्रो निःसर्वा वीरो प्रायच्छन् पुरये एतु प्रजानन्। पोषन्तव व्रते वयन्नरिष्येम कदाचन स्तोतारस्त इह स्मासि। परे पूषा परस्ताद्धस्तं दधातु दक्षिणं पुनर्नो नष्टमाजातु सन्नष्टेन गमेमहि। यस्ते स्तनश्च शयुर्यो मायो भूर्यस्सुं नयस्सहवो यस्सु दत्राः। येन विश्वा पुष्यासि वार्याणि सरस्वतिदमिह धाता वेकः। यस्ते ए पृथुस्तान इत्नुर्यऋष्वो देवः केतर्विश्वामाभूषाथीदं मानो अवधेर्विद्युता देव सस्यं मोतवाधी। रश्मिभिः सूर्यश्च सभाजामासमेतिश्चावतां प्रजापातेर्दुहितरौ संविधाने। येन असङ्गच्छा उपामासदिक्षाच्चारो वदानि पितरः सङ्गातेषु। विद्मते एतभे नामानरिष्टा नाम वा आसि। एते के च सभासदस्ते मे ए सन्तु सभासदः। एषामहं समासे एनानां वर्चो विज्ञानमादाते। अस्याः सर्वस्याः संसदो मामिन्द्र भगिनं कृणु। यद्वो मनः परा आगतं यद्बद्धमिह वेह वा तद्व आवर्तयामसि मयि वो रमतां मनाः। यथा सूर्यो नक्षत्राणामुद्यं स्तेजां स्यादते एवा स्त्रीणां च पुंसां च द्विषतां वर्च आदाते। अभित्यं देवं सावितारामोऽन्योः कविक्रातुम् अर्चामि सत्यसावं रत्नधामाभिप्रियं मतिम्। ऊर्ध्वायस्यामतिर्भा अतिद्युजत्सवे मणि सा वीर्हिदे एव प्रथमाया पित्रे वर्ष्माणामस्मै वरिमाणामस्मै। अधास्मभ्यं सवितर्वार्याणि दिवो देव आसु वा भूरि पश्वः। नमो ऊना देवः साविता वरेण्यो दधद्रत्नं दक्षं पितृभ्य आयुंषि। पिबात् सोमं मम दादेन मिष्टे परिज्माजुत्क्रमते अस्य धर्माणि। तां सावितः सत्यसा वंसचित्रामाहं व्रोणे सुमतिं विश्ववारां यामश्च कण्वो अदोहन् प्रपीनां सहस्राधारां महिषो भगाय बृहस्पते सवेतर्वर्धयेनं ज्योतयेनं महते सौभागाय संसीतं चित्सन्तरं संसीशाथि विश्वा एन मनो मदन्तु देवाः। धाता दाधातु नो रजिमीशा नो जगासस्पतेः स नः पूर्णेन यच्छतु। धाता दाधातु दाजुते प्राचीं जीवातुमक्षीतां वयं देवस्याधीमहि सुमतिं विश्वराधतः। धाता विश्वावार्या दधातु प्रजाकामाय दाजुते द्रोणे तस्मै देवा अमृतं संजायन्त विश्वे देवा अदितिस्तजोषाः। धाता रातिः सावितेदञ्जोषन्तां प्रजापातर्निधिपातर्णो अग्निः त्वष्टा विष्णु प्रजया संरराणो यजमानाय द्रवीणं दधातु प्रणाभस्व पृथिवी भिन्धी इदं दिव्यन्नभाः उद्नो दिव्यस्यानो धातरेसा नो विश्यादृतं नग्नं स्तातापनहिमो जाघान प्रणाभदां पृथिवी जीरदा आनुः आपश्चिदस्मै घृतमित्क्षारन्ति यत्र सोमस्तदमित्तत्र भद्रं प्रजापादर्जनयति प्रजा इमा प्रजापादर्जनयति प्रजा इमा। धाता दाधातु सुमनस्य मानः संजानानाः सम्मानसस्तयो पुष्टं पुष्टपतिर्दधातु। अन्वाद्यनो नो मदर्यज्ञं देवेषु मन्यताम् अग्निश्चाहव्यवाह नो भवातां दासुषे मम अन्विदानुमते त्वं मंसाशेषं च नस्कृधि जुजस्वा हव्यमाहूतं प्रजां देविररास्वनः अनुमन्यतामनुमन्यामानः प्रजावन्तं रजमक्षीयमानं तस्या वयं हेडासि मापि भूमसुमृडेके अस्त सुमतौ स्याम यत्ते नाम स्वहवं सुप्रणीतेनुमते अनुमतं सुदानु तेना आनो यज्ञं पिपृहि विश्ववारे रयन्नो देहि सुभगे सुवीरम् एं यज्ञमनो मतर्जगाम सुक्षेत्रदायै सुवीरदायै सुजातं भद्राख्यस्या प्रमातर्बभूव सेवं यज्ञमावतु देवगोपाम् अनोमतिः सर्वामिदं बभूव यत्तिष्ठात् चराति यदो च विश्वमे जाति तस्यास्ते देवि सुमतो स्यामानुमते अनहिमंसासेनः समेत विश्वेव च सापतिं दिवजेको विभुरति धृर्जनानां सपूर्व्यो नूतनमाविवाह सत्तं वर्त निरणो वावृत एकमित्पुरु अयं सहस्रमानो दृशे कावीनां मतिर्ज्योतिर्विधर्मणि ब्रध्नः समेते रषसः समैरयन् अरेपसस्तते एतत्स्वसारे मञ्जुमत्तामाश्चिते गोः दौष्वप्न्यन्दौर्जे वित्तन्नक्षो अभुवामराय्याः दुर्नाम्ने सर्वा दुर्वाचस्ता अस्मन्नासयामसि यन्न इन्द्रो अखानज्जदग्निर्विश्वे देवा मरुतो यत्स्वर्गाः तदस्मभ्यं सविता सत्यधर्मां प्रजापातरणो मदन्यच्छात् यो रोजासास्यभितारजांसि यो वीर्यैर्वीरतामासविष्ठां यो पत्ये एते अप्रातेतो सहोभिर्विष्णुमगन्वरुणं पूर्वहोतिः विष्णोन्नकं प्रावोचं वीर्याणि यः पार्थिवानिव जांसि यो अस्काभायदुत्तारं सधस्थं विचक्रमाणस्त्रेधोरुगायः प्रदद्विष्णुस्तवते वीर्याणि मृगो न भीमः कोचरोगीरिष्ठाः परावत आजागम्यात् परस्याः यस्योरुषत्रिविक्रमाणे प्रतिक्षियन्ति भुवनानि विश्वा उरुविष्णो विक्रामस्वोरुक्षया आयनस्कृधि घृतं घृतयोने बिभ्रप्रायज्ञपातन्तिरा इदं विष्णुर्विचक्रमे त्रेधा निदाधे पदा समूढमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः इतो धर्माणि धारयन् विष्णोः कर्माणि पश्चतयतो व्रतानि पस्पसे इन्द्रस्तेजः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरजाः दिवे एव चक्षुरातातं दिवो विष्णु उत वा पृथिव्या महो विष्णु उरोरन्तरिक्षात् हस्तौ पृणस्त बहुभिर्वसव्यैरा प्रयच्छ। दक्षिणादोत सव्यात् इडेवास्मां अनुवस्तां व्रतेन यस्याः पदे पनते देवयन्ताः घृतपादे सक्वारे सोमा पृष्ठोप यज्ञमस्थित वैश्वदेवी वेदस्वस्तिर्द्रुघणस्वस्तिः परशुर्वेदिः परशुर्न स्वस्ति अविष्कुतो यज्ञिया यज्ञकामास्ते देवासो यज्ञमिमञ्जूषन्ताम् अग्ना विष्णु महि तद्वां महित्वं पाथ घृतस्य गुह्यस्य नाम दमे एदमे सप्तरत्ना तथा नो प्रदेवाञ्जिह्वा घृतमाचारण्यात् अग्ना विष्णु महिधाम प्रियं वां वीधो घृतस्य गुह्याजुषाणौ दमे एदमे सुष्ठुत्या वा वृधानो प्रदेवाञ्जिह्वा घृतमुच्चारण्यात् स्वाक्तं मेद्या वा पृथिवी स्वाक्तं मित्रो आकरयं स्वाक्तं मे ब्रह्म। विस्वान् देवान् तान् त्वाच्छादावच्छावादामसि अहं वादामि नेत्वं सभाया महत्त्वं वद ममेन सस्तङ्गे बालो नान्यासां कीर्तयाश्चन यदि वासेति रोचनं तदेव नद्य स्थिरः इयं हमश्चन् त्वामोटानिर्बद्धे वन्यानायत् दिव्यं तु पर्णं पायसं बृहन्तामपाङ्गर्भं वृषभमोटाधीनाम् अभिपतो वृष्ट्या तर्पयन्तां मानो गोष्ठेरायिस्थां स्थापयाति यस्य व्रतं पशवो यन्ति सर्वे यस्य व्रत उपतिष्ठं तापाः यस्य व्रते पुष्टपतर्निविष्टस्तं धरस्त्वन्तमवासे हवामहे आ प्रत्यञ्चं दाचते दास्तं सुन्दरस्त्वन्तं पुष्टपतिं दयिष्ठां रायस्पोषं द्रवस्यं वसानां यहो वे मसदानं रखीणां। अजधन्वान्यत्यपस्तादर्धस्येनोनुदक्षा अवसानदर्शः तरन् विश्वाण्यवाराजांसेन्द्रेण सख्या शिव आजागम्यात् सेनोनुदक्षा दिव्यस्तो पर्णसहस्रापात् सदयो निर्वयोधाः सनो नयच्छात्वसेत्परामृतमस्माकामस्तु पितृषु स्वधावात्। नमुपक्लुप्तं क्लुप्तं श्रेयोपसेय आयत् सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागुस्तेजस्वानातपग्स्तपन्नभितपन्। ಅಲಮೇಲು ಮಂಗವು ನಿನ್ನಾತಡೆ. युञ्जे संयुमिति संयुं बार्हस्पत्यम् अब्रुवन् इमं नः यज्ञं स्वगेति स्वगा कुरु इति सः अब्रवीत्। परं वृणै यत् एव अब्राह्मणोक्त इत्यब्राह्मण उक्तः अश्रद्दधान इत्यश्रत् दधानः यजातै सा मे यज्ञस्य आशीरित्या आशीः असत् इति तस्मात् यत् अब्राह्मणोक्त इत्यब्राह्मण उक्तः अश्रद्दधान इत्यश्रत् दधानः यजते। संयुं संयुमिति संयुम् एव तस्य बार्हस्पत्यं यज्ञस्य आशीरित्या आशीः गच्छति एतत् मम इति अब्रवीत्। किं मे प्रजाया इति प्राजाया आह इति यः अपगुरात इत्यपागुरात एष तेन यातयात् यः निहनदिति निहनत् सहस्रेण यातयात् यः लोहितं करवत् यावतः प्रस्कद्येति प्रास्कद्य पागुंसून् संगृह्णादिति संगृह्णात् तावतः संवत्सरानिति संवत्सरान् पितृलोकमिति पितृलोकं न प्रेति जानात् इति तस्मात् ब्राह्मणाय न अपेति गुरेत न नीति हन्यात् न लोहितं कुर्यात् एतावता एन सा भवति। तत् संयोरिति संयोः एति वृणीमहे इति आह यज्ञम् एव तत् सुगेति स्वागा करोति तत् संयोरिति संयोः एति वृणीमहे इति आह संयमिति संयम् एव बार्हस्पत्यं भागधेयेनेति भागाधेयेन समिति अर्धयति। गातुं यज्ञाय गातुं यज्ञपतय इति यज्ञापतये इति आह आशिषमित्या आशिषम् एव एताम् एति शास्ते सोमं यजति रेतः एव तत् दधाति त्वष्टारं यजति रेतः एव हितं त्वष्टा रूपाणि वीति करोति देवानां पत्नीः यजति मिथुनत्वायेति मिथुनत्वाय अग्निं गृहपतिमिति गृहपतिं यजति प्रतिष्ठित्या इति प्रतिष्ठित्यै जामी वै एतत् यज्ञस्य क्रियते। यत् आज्येन प्रयाजा इति प्रयाजाः इज्यन्ते आज्येन पत्नी संयाजा इति पत्नी संयाजाः ऋचम् अनुच्येत्यनुच्य पत्नी संयाजानामिति पत्नी संयाजानां ऋचा यजति। अजामि त्वायेत्यजामि त्वाय अथो इति मिथुनत्वायेति मिथुनत्वाय यो दीक्षामतिरेचयति। सप्ताहं प्रचरन्ति सप्त वै शीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। ॐ महादेव्यै च नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। you.